Okay, so will start. Padma மாமி, நீங்கள் சொல்கிறீங்களா? சொல்றேன். மாம் கேசவோ. மாம் கேசவோ, மாம் கேசவோ. கதயா பிராதரவ்யாத். गदया प्रातरव्याद्, गदया प्रातरव्याद्। மாம் கேசவோ கதயா பிராதரவ்யாத். मां केशवो गदया प्रातरव्याद्, मां केशवो गदया प्रातरव्याद्। கோவிந்த ஆசங்கவமா கோவிந்த. गोविन्द, गोविन्द। आसङ्गवमात्तवेणुः। आसङ्गवमात्तवेणुः, आसङ्गवा आसङ्गवाम आसङ्गवमात्तवेणुः, आसङ्गवमात्तवेणुः। गोविन्द आसङ्गवमात्तवेणुः। गोविन्द आसङ्गवमात्तवेणुः, गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राह्न। नारायणः प्राह्ण, नारायणः प्राह्ण। उदात्तशक्तिः। उदात्तशक्तिः, उदात्तशक्तिः। नारायणः प्राह्ण उदात्तशक्तिः। नारायणः प्राह्ण उदात्तशक्तिः, नारायणः प्राह्ण उदात्तशक्तिः। मध्यन्तिने। मध्यन्दिने, मध्यन्दिने। विष्णुररीन्द्रपाणिः। विष्णुररीन्द्रपाणिः, विष्णुररीन्द्रपाणिः। मध्यन्दिने विष्णुररीन्द्रपाणिः। मध्यन्ति विष्णुररीन्द्रपाणिः, मध्यन्दिने विष्णुररीन्द्रपाणिः। मां केशवो गदया प्रातरव्यात्। मां केशवो गदया प्रातरव्याद्, मां केशवो गदया प्रातरव्याद्। गोविन्द आसङ्गवमात्तवेणुः। गोविन्दासङ्गवमात्तवेणुः, गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राह्ण उदात्तशक्तिः। नारायणः प्राह्ण उदात्तशक्तिः, नारायणः प्राह्ण उदात्तशक्तिः। मध्यन्तिने विष्णुररीन्द्रपाणिः। मध्यन्दिने विष्णुररीन्द्रपाणिः, मध्यन्दिने विष्णुररीन्द्रपाणिः। ஒரு டவுட்டு. ஆ, சொல்லுங்க. அதில் தமிழில் வந்து பிராண் பிராகன் பிராகன் பிராக்னான்னு போட்டிருக்கு. ஆமா. அது பிரான்ஹ சொல்கிறோம் நம்ம, இதான் கரெக்டா? அது அந்த அந்த ஹகாரம் வந்தா மட்டும் ஒரு எக்ஸெப்ஷன் இருக்கு. ஓகே. பிராண்ண பிராஹ்னன்னு தான் இருக்கும். இருக்கு. ஓகே. பிரம்மன்னு சொல்றோம், பிரஹ்மன்னு எழுதுவா, சொல்றாச்சே பிரம்மன்னு சொல்லுவா. ஓகே. பிராமணன் பிராஹ்மணன்னு தான் இருக்கும், ஆனா சொல்றாச்சே பிராமணன்னு சொல்லுவா. அதே மாதிரிதான் பிராஹ்னன்னு இருக்கும், சம்ஸ்கிருதத்துலயும் பிராஹ்னன் தான் இருக்கு, ஆனா சொல்றாச்சே ப்ரொனன்சியேஷன். ஓகே, சரி. ஓகே. சான்ஸ்கிரிட்ல அந்த ஒரு இதுக்கு மட்டும் எக்ஸெப்ஷன் உண்டு. தேவோபராஹ்னே. தேவோபராஹ்னே, தேவோபராஹ்னே. அதுவும் வந்து அந்த ஹகாரத்தை ஃபுல்லாவும் சொல்றது இல்ல, பரான்ஹே. இந்த நாவை வந்து கொஞ்சம் ஸ்ட்ரெஸ் பண்ணி நான் இல்லாம ந அப்படி. ஓகே. देवोपराह्णे। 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 मधुहोग्रधन्वा। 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 देवोपराह्णे मधुहोग्रधन्वा। देवोपराह्णे मधुहोग्रधन्वा। देवोपराह्णे मधुहोग्रधन्वा। सायं त्रिधामावतु। सायं त्रिधामावतु। सायं माधवो मां। माधवो मां। सायं त्रिधामावतु माधवो मां। सायं त्रिधामावतु माधवो मां। सायं त्रिधामावतु माधवो मां। दोषे ऋषिकेश। दोषे हृषीकेश। दोषे हृषीकेश। उतार्धरात्रे। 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 दोषे दोषे दोषो सुल्टेनो दोषे दोषे ऋषिकेश उतार्धरात्रे। दोषे हृषीकेश उधार्धरात्रे। दोषे हृषीकेश उधार्धरात्रे। निशीथ एकोऽवतु। निशीथ एकोऽवतु। निशीथ एकोऽवतु। पद्मनाभः। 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 निशीथ एकोऽवतु पद्मनाभः। निशीथ एकोऽवतु पद्मनाभः। निशीथ एकोऽवतु पद्मनाभः। देवोपराह्णे मधुहोग्रधन्वा। देवोपराह्णे मधुहोग्रधन्वा। देवोपराह्णे मधुहोग्रधन्वा। सायं त्रिधामावतु माधवो मां। सायं त्रिधामावतु माधवो मां। सायं त्रिधामावतु माधवो मां। दोषे ऋषिकेश उतार्धरात्रे। दोषे हृषीकेश उधार्धरात्रे। दोषे हृषीकेश उतार्धरात्रे। निशीथ एकोऽवतु पद्मनाभः। निशीथ एकोऽवतु पद्मनाभः। निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा। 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 पररात्र ईशः। पररात्र ईशः। पररात्र ईशः। श्रीवत्सधामा पररात्र ईशः। श्रीवत्सधामा पररात्र ईशः। श्रीवत्सधामा पररात्र ईशः। प्रत्यूष ईशो। प्रत्यूष ईशो। பிரத்யூஷ ஈஷோ. ஸோ இப்போ நம்ம பிரித்து சொல்கிறதுனால அசிதரோன்னு சொல்கிறேன். சேர்க்கறச்சே பிரத்யூஷ ஈஷோசிதரோ அப்படின்னு சேர்த்துடணும். அசிதரோ ஜனார்தனஹ. அசிதரோ ஜனார்தனஹ. அசிதரோ ஜனார்தனஹ. பிரத்யூஷ ஈஷோசிதரோ ஜனார்தனஹ. பிரத்யூஷ ஈஷோசிதரோ ஜனார்தனஹ. பிரத்யூஷ ஈஷோசிதரோ ஜனார்தனஹ. தாமோதரோ வியாதனு தாமோதரோ. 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 அவ்யாதனுசந்தியம் பிரபாதே. அவ்யாதனுசந்தியம் பிரபாதே. அவ்யாதனுசந்தியம் பிரபாதே. தாமோதரோ வியாதனுசந்தியம் பிரபாதே. தாமோதரோ வியாதனுசந்தியம் பிரபாதே. दामोदरो व्यादनुसन्ध्यं प्रभाते। विश्वेश्वरो भगवान्। विश्वेश्वरो भगवान्। विश्वेश्वरो भगवान्। कालमूर्तिः। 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 विश्वेश्वरो भगवान् कालमूर्तिः। विश्वेश्वरो भगवान् कालमूर्तिः। विश्वेश्वरो भगवान् कालमूर्तिः। श्रीवत्सधामा पररात्र ईशः। श्रीवत्सधामा पररात्र ईशः। श्रीवत्सधामा पररात्र ईशः। प्रत्यूष ईशोऽसि धरो जनार्दनः। प्रत्यूष ईशोऽसि धरो जनार्दनः। प्रत्यूष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते। दामोदरो व्यादनुसन्ध्यं प्रभाते। दामोदरो व्यादनुसन्ध्यं प्रभाते। विश्वेश्वरो भगवान् कालमूर्तिः। विश्वेश्वरो भगवान् कालमूर्तिः। विश्वेश्वरो भगवान् कालमूर्तिः। Thank you mummy. Gayatri mummy சொல்றேன். चक्रं युगान्तानल। चक्रं युगान्तानल। चक्रं युगान्तानल। दिग्मनेमि। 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 चक्रं युगान्तानल दिग्मनेमि। चक्रं युगान्तानल दिग्मनेमि। चक्रं युगान्तानल दिग्मनेमि। भ्रमत्समन्तात्। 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 भगवत्प्रयुक्तं। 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 भ्रमत्समन्तात् भगवत्प्रयुक्तं। भ्रमत्समन्तात् भगवत्प्रयुक्तं। भ्रमत्समन्तात् भगवत्प्रयुक्तं। दन्दग्धि। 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 अरिसैन्यमाशु। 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 दन्दग्ध्यरिसैन्यमाशु। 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 दन्दग्धि दन्दग्ध्यरिसैन्यमाशु। दन्दग्धि दन्दग्ध्यरिसैन्यमाशु। दन्दग्धि दन्दग्ध्यरिसैन्यमाशु। कक्षं यथा। कक्षं यथा। कक्षं यथा। पातसखो हुताशः। पादसको हुदासः। वादसको हुदासः। कक्षं यथा वातसखो हुताशः। कक्षं यथा वादसको हुदासः। कक्षं यथा वादसको हुदासः। चक्रं युगान्तानलदिग्मनेमि। चक्रं युगान्तानलदिग्मनेमि। चक्रं युगान्तानलदिग्मनेमि। भ्रमत्समन्तात् भगवत्प्रयुक्तम्। भ्रमत्समन्तात् भगवत्प्रयुक्तम्। भ्रमत्समन्तात् भगवत्प्रयुक्तम्। दन्दग्धि दन्दग्ध्यरिसैन्यमाशु। दन्दग्धि दन्दग्ध्यरिसैन्यमाशु। दन्दग्धि दन्दग्ध्यरिसैन्यमाशु। कक्षं यथा वातसखो हुताशः। कक्षं यदा वादसकोहुदासः। कक्षं यदा वादसकोहुदासः। गतेशनिस्पर्शण। गदेश निर्पर्शन। गदे निस्पर्शण। सारी। निस्पर्शण। गदेश निस्पर्शण। गदेश निस्पर्शण। विस्फुलिङ्गे। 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 गतेशनिस्पर्शणविस्फुलिङ्गे। गदेश निस्पर्शण विस्फुलिङ्गे। गदेश निस्पर्शण विस्फुलिङ्गे। निष्पिण्डी। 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 अजितप्रयासी। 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 निष्पिण्ड्यजितप्रयासी। निष्पिण्ड निष्पिण्ड निष्पिण्ड्यजित। निष्पिण्ड्यजितप्रयासी। निष्पिण्ड्यजितप्रिया प्रयासी। प्रियासि। प्रिया। निष्पिण्ढि। निष्पिण्ढि निष्पिण्ड्यजितप्रियासि। निष्पिण्डि निष्पिण्ड्यजितप्रियासि। निष्पिण्डि निष्पिण्ड्यजितप्रियासि। कूष्माण्ड। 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 वैनायक यक्षरक्षो। वैनायकयक्षरक्षो। वैनायकयक्षरक्षो। कूष्माण्डवैनायकयक्षरक्षो। सुष्माण्डवैनायकयक्षरक्षो। सुष्माण्डवैनायकयक्षरक्षो। भूतग्रहांश्चूर्णय। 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 चूर्णयारीन्। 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 भूतग्रहांश्चूर्णय चूर्णयारीन्। भूतग्रहांश्चूर्णय चूर्णयारीन्। भूतग्रहांश्चूर्णय चूर्णयारीन्। गतेशनिस्पर्शणविस्फुलिङ्गे। गदेश निष्पर्षण विस्फुलिङ्गे। गदेश निष्पर्षण विस्फुलिङ्गे। निष्पिण्ढि निष्पिण्ढि निष्पिण्ढ्यजितप्रियासि। निष्पिण्डि निष्पिण्ड्यजितप्रियासि। निष्पिण्डि निष्पिण्ड्यजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो। शुष्माण्डवैनायगयक्षरक्षो। शुष्माण्डवैनायगयक्षरक्षो। भूतग्रहांश्चूर्णय चूर्णयारीन्। भूतग्रहांश्चूर्णय चूर्णयारीन्। भूतग्रहांश्चूर्णय चूर्णयारीन्। 5 minutes இருக்கு. We can do one more shloka. Okay. त्वं यातु धान। त्वं यातुदान। त्वं यातुदान। प्रमथ प्रेतमातृ। प्रमदः प्रेदमातृ। प्रमदः प्रेदमातृ। त्वं यातु धान प्रमथ प्रेतमातृ। त्वं यातुदानः प्रमदः प्रेदमातृ। त्वं यातुदानः प्रमदः प्रेदमातृ। पिशाच विप्रग्रह। पिशाच। पिशाचविप्रग्रह पिशाचविप्रग्रह घोरदृष्टीन् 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 पिशाचविप्रग्रह घोरदृष्टीन् पिशाचविप्रग्रह घोरदृष्टीन् पिशाचविप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय तरेन्द्रविद्रावय तरेन्द्रविद्रावय कृष्णपूरितो कृष्णभूरितो कृष्णभूरितो दरेन्द्रविद्रावय कृष्णपूरितो तरेन्द्रविद्रावय कृष्णभूरितो तरेन्द्रविद्रावय कृष्णभूरितो भीमस्वनोरेः भीमस्वनोरेर्हे भीमस्वनोर्हे हृदयानि कम्पयन् हृदयानि कम्पयन् हृदयानि कम्पयन् भीमस्वनोरेर्हृदयानि कम्पयन् भीमस्वनोर्हेर्हृदयानि कम्पयन् भीमस्वनोर्हेर्हृदयानि कम्पयन् त्वं यातु धानप्रमथः प्रेतमातृ त्वं यादुदानः प्रमदः प्रेदमातृ त्वं यादुदानः प्रमदः प्रेदमातृ पिशाचविप्रग्रह घोरदृष्टीन् पिशाचविप्रग्रह घोरदृष्टीन् पिशाचविप्रग्रह घोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो तरेन्द्रविद्रावय कृष्णपूरितो तरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् भीमस्वनोर्हेर्हृदयानि कम्पयन् भीमस्वनोर्हेर्हृदयानि कम्पयन्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। Thanks a lot.